Hare Krishna, all of you. We are learning Rama Raksha Stotram. Today we will be learning from 35th verse. 35th verse is the verse which is taken from Vishnu Sahasranam, which we have already learned. So let us revise that directly after reading the meaning of that. I bow again and again to Sri Rama, who destroys all dangers, gives all wealth, and is praised in the entire universe. All of you repeat after me. Apadamapahartaram आपदामपहर्तारं Dataram Sarvasampadam दातारं सर्वसम्पदां Lokabhiramam Shriramam लोकाभिरामं श्रीरामं Bhuyo Bhuyo Namamyaham. भूयो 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 नमाम्यहम् नमाम्यहम्। Line by line. Apadamapahartaram Dataram Sarvasampadam दातारं सर्वसम्पदां Lokabhiramam Shriramam Bhuyo Bhuyo Namamyaham. लोकाभिरामं अभिरामं श्रीरामं श्रीरामं भूयो भूयो नमाम्यहम् नमाम्यहम्। Apadamapahartaram Dataram Sarvasampadam Lokabhiramam Shriramam Bhuyo Bhuyo Namamyaham. आपदामपहर्तारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो नमाम्यहम्। Verse number 36. Let us learn that. Bharjanam भर्जनं Bhava Bijanam भवबीजानां Arjanam अर्जनं Sukha सुख Sampadam संपदां Tarjanam तर्जनं Yamadutanam यमदूतानां Rama Rameti रामेति Garjanam. गर्जनं I will read out the meaning of that first. Ramanamam destroys rebirth, gives happiness and wealth. Ramanamam chanting sounds like lion's roar that drives away messengers of Yama, Lord of Death. Let us learn in 4 parts. Bharjanam Bhavabijanam भर्जनं भवबीजानां Arjanam Sukha Sampadam सुखसम्पदां Tarjanam Yamadutanam यमदूतानां Rama Rameti Garjanam गर्जनं Bharjanam Bhavabijanam Arjanam Sukha Sampadam Tarjanam Yamadutanam Rama Rameti Garjanam गर्जनं Bharjanam Bhavabijanam Arjanam Sukha Sampadam Tarjanam Yamadutanam Rama Rameti Garjanam भर्जनं भवबीजानां सुखसम्पदां अर्जनं यमदूतानां रामरामेति गर्जनम् Bharjanam Bhavabijanam भर्जनं भवबीजानां
भर्जनं भवबीजानां भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् अर्जनं सुखसम्पदाम् अर्जनं सुखसम्पदाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानाम् तर्जनं यमदूतानाम् तर्जनं यमदूतानाम् तर्जनं यमदूतानां राम रामेति गर्जनम् राम रामेति गर्जनम् राम रामेति गर्जनम् राम रामेति गर्जनम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् भर्जना भवबीजानाम् अर्जनं सुखसम्पदाम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम् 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 भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम् अर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् अर्जनं यमदूतानाम् रामेति गर्जनम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम् भर्जनं भवबीजानाम् अर्जनं सुखसम्पदाम् अर्जनं यमदूतानाम् राम रामेति गर्जनम् Verse number 37. Ramo, I'm sorry, word by word एक बार खत्म कर देंगे. राजमणिः सदा विजयते भजे निशाचर दासोऽस्म्यहं नास्ति परतरं चित्तलयः उद्धर भवतु मे. I'm not sure, sometimes here the word to word is not exactly translated from the shloka. Anyway, we will leave it as it is now. एक minute meaning संपन्न करें. Those who chant Namam of Rama, who is the jewel of kings, will always get victory. Salutations to Lord Rama, who destroys the dark forces, demons. There is nothing better than chanting Ramanamam and surrendering to his feet. Chanting Ramanamam always in one's mind makes life better. Hare Krishna. थर्टी सिक्स वर्ष यही है क्या? थोड़ा ऊपर दिखाओ एक मिनट.
36 दिया हो गया, भजन हो गया 37. ओके, मुझे थोड़ा सा फर्क लग रहा है. एनीवे, इफ आई मेक मिस्टेक आई विल हैव टू करेक्ट लेटर. 37. रामो राजमणि सदा विजयते. रामो राजमणि सदा विजयते सदा विजयते. रामं रमेशं भजे. रामं रमेशं भजे. रामेणाभिहता. रामेणाभिहता. निशाचरचमू निशाचरचमू रामाय तस्मै नमः. रामाय तस्मै नमः. रामान्नास्ति रामान्नास्ति परायणं परतरम्. परायणं परतरम्. रामस्य दासोऽस्म्यहम्. रामस्य दासोऽस्म्यहम्. Pronounce properly the second word. Dasosmyaham. दासोऽस्म्यहम्. There are two letters, half sa, half ma. Okay. And then here comes Dasosmyaham. अहम्. Rame chittalayaha. रामे चित्तलयः Sada bhavatu me. सदा भवतु मे. Ho Rama. भो राम Mam uddharaha. Ramo Rajamani sada vijayate. रामो राजमणि सदा विजयते. Ramam Rame. I am not sure Ramesham or Ramesham. Ramesham bhaje Ramenabhihata. रामं रमेशं रामेणाभिहता. निशाचरचमू रामाय तस्मै नमः. निशाचरचमू रामाय तस्मै नमः. रामान्नास्ति परायणं परतरम्. रामान्नास्ति परायणं परतरम्. रामस्य दासोऽस्म्यहं रामे चित्तलय. रामस्य दासोऽस्म्यहं रामे चित्तलयः. सदा भवतु मे भो राम माम् उद्धराः. सदा भवतु मे भो राम माम् उद्धराः. अभी तीन लाइन एक साथ. रामो राजमणि सदा विजयते. रामं रमेशं भजे रामेणाभिहता. निशाचरचमू रामाय तस्मै नमः. रामो राजमणि रामं रमेश भजे रामेणाभिहता. निशाचरचमू रामाय तस्मै नमः. रामान्नास्ति परायणं परतरं. रामस्य दासोऽस्म्यहं रामे चित्तलयः. सदा भवतु मे भो राम मामुद्धराः. रामो पूरा श्लोक. रामो राजमणि सदा विजयते. रामं रमेशं भजे रामेणाभिहता. निशाचरचमू रामाय तस्मै नमः. रामान्नास्ति परायणं परतरं. रामस्य दासोऽस्म्यहं रामे चित्तलयः.
सदा भवतु मे भो राम माम् उद्धराः। रामो राजमणि सदा विजयते रामं रमेश भजे रामेण निशाचरं रामाय तस्मै नमः परतरं रामस्य भवतु मे भो I will sing the entire one. थोड़ा वर्ड्स ज़्यादा है, थोड़ा ट्यून भी अलग है, so थोड़ा complicated भी है, therefore of all these reasons. So listen once how it is being sung. रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम माम् उद्धराः। I just sang for you to know. ठीक है, अभी लाइन बाय लाइन जाएंगे। रामो राजमणि सदा विजयते रामो राजमणि सदा विजयते रामो राजमणि सदा विजयते रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता रामं रमेशं भजे रामं रमेशं भजे रामेणाभिहता आचरचमू रामाय तस्मै नमः निशाचरचमू रामाय तस्मै नमः Will take this part as 37A and first master this. रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता रामो राजमणि सदा विजयते रामं भजे रामेणाभिहता। Without leaving the breathing, you have to go at one stroke. That is beautiful. रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता रामो राजमणि सदा विजयते रामेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः आचरचमू रामाय तस्मै नमः Now we will complete only this part. रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामो राजमणि सदा विजयते रामं भजे रामेणाभिहता रामाय तस्मै नमः
रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरा चमू रामाय तस्मै नमः रामो राजमणि सदा जमनि सदा विजयते विजयते रामं रामं रामेणाभिहता निशाचर रामाय तस्मै नमः Next part we will learn. रामान्नास्ति परायणं परतरम् रामान्नास्ति परायणं परतरम् रामस्य दासोऽस्म्यहं रामे चित्तलयः रामस्य दासोऽहं रामे चित्तलयः रामस्य दासोऽस्म्यहं रामे चित्तलयः रामस्य दासोऽहं रामे चित्तलयः तदा भवतु मे भो राम माम् उद्धराः तदा भवतु मे राम ममुद्धरः तदा भवतु मे भो राम माम् उद्धराः अभी ये तीनों लाइन एक साथ मैं बोल रहा हूँ, आप अच्छे सुनकर अच्छी तरह से दोहराना। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम माम् उद्धराः रामे चित्तलयः तदा भवतु मे वो राम रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम माम् उद्धराः पूरा श्लोक अच्छी तरह से सुनकर दोहराना। रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम माम् उद्धराः रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमूरामाय तस्मै नमः रामस्य परायणं परतरं रामस्य दासोऽहं रामेणाभिहता मे वो राम Yes, one more time. Try to chant 1 and 2 and 4 and 5 in one breath. There is a beauty in chanting in that way. Okay. रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता
निशाचर चमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम माम् उद्धराः। रामदासमणि सदा विजयते रामवीरं तस्मै नमः। रामन्नास्ति परायणं रामे चित्तलयः भवतु मे भो राम Hare Krishna. 38th verse is already learned. That is the concluding verse. We will chant once. Hare. Here it is. Sri Rama Rama Rameti. Yes. Sri Rama Rama Rameti. Sri Rama Rameti. Rame Rame Manorame. Rame Manorame. Sahasranama Tattulям. Sahasranam Rama Nama Varanane. If you keep chanting Ramanamam like Rama, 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 it is equivalent to chanting 1000 names of Lord Vishnu. Vishnu Sahasranama Stotram. Iti Shri Bhuda Kaushika. Iti Shri Bhuda Kaushika Virachitam. Shri Rama Raksha Stotram Sampurnam. Hare Krishna, Hare Krishna. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Krishna Krishna Hare Hare. Hare Rama, Hare Rama. Hare Rama, Hare Rama. Rama Rama, Hare Hare. Rama Rama, Hare Hare. आज सीखा हुआ श्लोक का एक बार मेरे से पारायण होगा. All of you listen. Verse 35 to 38. आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्. भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम्. रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः. रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम माम् उद्धराः. श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने. इति श्रीबुधकौशिक विरचितं श्रीराम रक्षा स्तोत्रं संपूर्णं. श्री सीतारामचंद्रार्पणमस्तु.
हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे